एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयोऽवतस्थे तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पूरस्तन्मृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तोये शैत्यं दाहकत्वं च वह्नौ तापो भानौ शीतभानौ प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पी यत्तच्छम्भो त्वं ततस्त्वां प्रपद्ये शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धि-वेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रं एष जन्मापि नाख्याः नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान् कामान् पूरयेस्तत् भजे त्वां त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽतिशान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बालस्तत्किं यत्त्वं नास्यतस्त्वां नतोऽस्मि एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयोऽवतस्थे तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये
रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पुरस्तमृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तो ये शैत्यं दाहकत्वं च वह्नौ तापो भानो शीतभानो प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पी र्यत्तच्छम्भो त्वं ततस्त्वां प्रपद्ये शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धिवेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रं नेशजन्मापि नाख्या नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान् कामान् पूरयेस्तद् भजे त्वं त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽति शान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बाला स्तत्किं यत्त्वं नास्यतस्त्वं नतोऽस्मि एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयोऽवतस्थे तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पुरस्तन्मृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तो ये शैत्यं दाहकत्वं च वह्नौ तापो भानौ शीतभानौ प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पी र्यत्तच्छम्भो त्वं ततस्त्वां प्रपद्ये
शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धि-वेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रमेष जन्मापि नाख्याः नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान् कामान् पूरयेस्तत् भजे त्वां त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽति शान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बालस्तत्किं यत्त्वं नास्यतस्त्वां नतोऽस्मि एकं ब्रह्म वा द्वितीयं समस्तं सत्यं सत्यं नेह नास्ति किञ्चित् एको रुद्रो न द्वितीयो वतस्थे तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रूप्यं नैरः पुरस्तमृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तोये शैत्यं दाहकत्वं च वह्नौ तापो भानो शीतभानो प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पी यत्तच्छम्भो त्वं ततस्त्वां प्रपद्ये शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धि-वेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रं
शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान् कामान् पूरयेस्तद् भजे त्वं त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽतिशान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बालस्तत्किं यत्त्वं नास्यतस्त्वं नतोऽस्मि एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयोऽवतस्थे तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पूरस्तन्मृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तोये शैत्यं दाहकत्वं च वह्नौ तापो भानौ शीतभानौ प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पी यत्तच्छम्भो त्वं ततस्त्वां प्रपद्ये शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धीवेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रं एष जन्मापि नाख्या नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान् कामान् पूरयेस्तद् भजे त्वां त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽतिशान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बालस्तत्किं यत्त्वं नास्यतस्त्वां नतोऽस्मि एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नानास्ति
रुद्रो न द्वितीयो वतस्थे तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पुरस्तं मृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तोये शैत्यं दाहकत्वं च वह्नौ तापो भानो शीतभानो प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पे यत्तच्छम्भो त्वं ततस्त्वां प्रपद्ये शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धिवेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रं नेशजन्मापि नाख्या नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान् कामान् पूरयेस्तद् भजे त्वं त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽति शान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बाला स्तत्किं यत्त्वं नास्यतस्त्वं नतोऽस्मि एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयो वतस्थे तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पुरस्तन्मृगाख्ये मरीचौ यद्वत् तद्वद्
विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तोये शैत्यं दाहकत्वं च वह्नौ तापो भानौ शीतभानौ प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पी त्यक्तच्छम्भो त्वं ततस्त्वां प्रपद्ये शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धीवेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रं एष जन्मापि नाख्या नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान् कामान् पूरयेस्तत् भजे त्वां त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽतिशान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बालस्तत्किं यत्त्वं नास्यतस्त्वां नतोऽस्मि एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नास्ति किञ्चित् एको रुद्रो न द्वितीयो वतस्थे तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पुरस्तं मृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तोये शैत्यं दाहकत्वं च वह्नौ तापो भानौ शीतभानौ प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पी त्यक्तच्छम्भो त्वं ततस्त्वां प्रपद्ये शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं
रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धिवेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रं नेशजन्मापि नाख्या नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान् कामान् पूरयेस्तद् भजे त्वं त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽति शान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बाला स्तत्किं यत्त्वं नास्यतस्त्वं नतोऽस्मि एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयोऽवतस्थे तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पूरस्तन्मृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तोये शैत्यं दाहकत्वं च वह्नौ तापो भानौ शीतभानौ प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पी यत्तच्छम्भो त्वं ततस्त्वां प्रपद्ये शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धिवेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रं नेश जन्मापि नाख्या नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रि
त्रिलोक्याः सर्वान् कामान् पूरयेस्तत् भजे त्वां त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽति शान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बालस्तत्किं यत्त्वं नास्यतस्त्वां नतोऽस्मि एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नास्ति किञ्चित् एको रुद्रो न द्वितीयो वतस्थे तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पुरस्तं मृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तोये शैत्यं दाहकत्वं च वह्नौ तापो भानो शीतभानो प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पे यत्तच्छम्भो त्वं ततस्त्वां प्रपद्ये शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धिवेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रं नेश जन्मापि नाख्या नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान् कामान् पूरयेस्तत् भजे त्वं त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽति शान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बालस्तत्किं यत्त्वं नास्यतस्त्वां नतोऽस्मि एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नास्ति किञ्चित् एको रुद्रो न द्वितीयो वतस्थे
तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पूरस्तन्मृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तोये शैत्यं दाहकत्वं च वह्नौ तापोभानौ शीतभानौ प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पी त्यक्तच्छम्भो त्वं ततस्त्वां प्रपद्ये शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धीवेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रं एष जन्मापि नाख्या नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान् कामान् पूरयेस्तत् भजे त्वां त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽति शान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बालस्तत्किं यत्त्वं नास्यतस्त्वां नतोऽस्मि एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयो वतस्थे तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पूरस्तन्मृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो
यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तोये शैत्यं दाहकत्वं च वह्नौ तापो भानो शीतभानो प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पी यत्तच्छम्भो त्वं ततस्त्वां प्रपद्ये शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धि नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रं नेशजन्मापि नाख्या नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान् कामान् पूरयेस्तद् भजे त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽतिशान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बाला स्तत्किं यत्त्वं नास्यतस्त्वं नतोऽस्मि एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयोऽवतस्थे तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पूरस्तन्मृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तोये शैत्यं दाहकत्वं च वह्नौ तापो भानौ शीतभानौ प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पी यत्तच्छम्भो त्वं ततस्त्वां प्रपद्ये शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः
कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धि-वेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रं एष जन्मापि नाख्या नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान् कामान् पूरयेस्तत् भजे त्वां त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽति शान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बालस्तत्किं यत्त्वं नास्यतस्त्वां नतोऽस्मि एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नास्ति किञ्चित् एको रुद्रो न द्वितीयो वतस्थे तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पुरस्तं मृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तोये शैत्यं दाहकत्वं च वह्नौ तापो भानो शीतभानो प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पी यत्तच्छम्भो त्वं ततस्त्वां प्रपद्ये शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धि-वेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रं नेष जन्मापि नाख्या नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान्
त्वं गौरीशस्त्वं च नग्नोऽतिशान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बालस्तत्किं यत्त्वं नास्यतस्त्वं नतोऽस्मि। एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयो वतस्थे तस्मादेकं त्वां प्रपद्ये महेशम् एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूपेष्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेकस्तस्मान्नान्यं त्वां विनेशं प्रपद्ये। रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पूरस्तन्मृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम्। तोये शैत्यं दाहकत्वं च वह्नौ तापो भानौ शीतभानौ प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पी यत्तच्छम्भो त्वं ततस्त्वां प्रपद्ये। शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये। नो वेदस्त्वामीश साक्षाद्धीवेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये। नो ते गोत्रं एष जन्मापि नाख्या नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान् कामान् पूरयेस्तत् भजे त्वां त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽतिशान्तः त्वं वै वृद्धस्त्वं युवा त्वं च बालस्तत्किं यत्त्वं नास्यतस्त्वां नतोऽस्मि। एकं ब्रह्म वा द्वितीयं समस्तम् सत्यं सत्यं नेह नानास्ति किञ्चित् एको रुद्रो न द्वितीयो वतस्थे तस्मादेकं त्वां प्रपद्ये महेशम्। एकः कर्ता त्वं हि विश्वस्य शम्भो नानारूप
विश्वेकरूपोऽस्य रूपः यद्वत् प्रत्यस्वर्ग एकोऽप्यनेक तस्मान्नान्यं त्वां विनेशं प्रपद्ये रज्जौ सर्पः शुक्तिकायां च रूप्यम् नैरः पुरस्तं मृगाख्ये मरीचौ यद्वत् तद्वद् विश्वगेश प्रपञ्चो यस्मिन् ज्ञाते तं प्रपद्ये महेशम् तोये शैत्यं दाहकत्वं च वह्नौ तापो भानो शीतभानो प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पे यत्तच्छम्भो त्वं ततस्त्वां प्रपद्ये शब्दं गृह्णास्य श्रवास्त्वं हि जिघ्रे रघ्राणस्त्वं व्यङ्घ्रिरायासि दूरात् व्यक्षः पश्येस्त्वं रसज्ञोऽप्यजिह्वः कस्त्वां सम्यग् वेद्यतस्त्वां प्रपद्ये नो वेदस्त्वामीश साक्षाद्धिवेद नो वा विष्णु विधाताखिलस्य नो योगीन्द्रानेन्द्रमुख्याश्च देवा भक्तो वेद त्वामतस्त्वां प्रपद्ये नो ते गोत्रं नेशजन्मापि नाख्या नो वा रूपं नैव शीलं न देशः इत्थं भूतोऽपीश्वरस्त्वं त्रिलोक्याः सर्वान् कामान् पूरयेस्तद् भजे त्वत्तः सर्वं त्वं हि सर्वं स्मरारे त्वं गौरीशस्त्वं च नग्नोऽतिशान्तः त्वं